अथ शनिस्तोत्रम् अस्य श्रीशनैश्चरस्तोत्रमन्त्रस्य दशरथऋषिः शनैश्चरो देवता तिष्ठुप्पछन्दः शनैश्चर विनियोगः दशरथ उवाच कोणान्तको रौद्रमोथ प्रभुः कृष्णः शनि पिङ्गलमदसौरिः नित्यम् स्मृतो यो हरति च पीडाम् तस्मै नमः शिरभिनन्दनाय सुरा सुरा किम् पुरषा गणेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीडन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय नरा नरेन्द्रा पशवो मृगेन्द्रा वनशाश्च ये कीटपतङ्गभृगः पीडन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशाः पुरपतन्नानि पीडन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय तिलैर्यवैश्माशु गुडानदानैल्लाहेन निलाम्बरदानतो वा प्रीणाति मन्त्रै निंशवासरे च तस्मै नमः श्रीरविनन्दनाय प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायाम् यो योगिनाम् ध्यानगतोऽपि सुष्मस्तस्मै नमः श्रीरविनन्दनाय अन्यप्रदेशास्त्वगृहम् प्रविष्टस्त्वदियवारे स नरः सुखी स्यात गृहादन्तो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय स्रष्टा स्वयम्भूर्भूर्वलत्रयस्य क्लाता हरि संहरते पिनाकी एकश्रीधारुग्यजु साममौतिस्तस्मै नमः श्रीरवीनन्दनाय षन्नष्टकम् यः पठति प्रभाते म् सुपुत्रैः पशुबान्धवैश्च पठेश्च सौख्यम् भुवि भोगयुक्तम् प्राप्नोति निर्माणपदम् परः सा ऊणस्तपिङ्गलो ब्रभू कृष्णो रोद्रोऽको यमः सौरिः शनैश्चरो मन्दः पलादेन संस्तुतः एतानि दशनामानि प्रातरुत्थाय पठे शनैश्चर कृताम् पिडा न कदाचित् भविष्यति इति श्री दशरथप्रोक्तम् श्रीशनैश्चरस्तोत्रम् सम्पूर्णम्